करुणां पदें वन्दे सूर्यप्रतापवर्णहरिणं वन्दे मुकुन्दप्रियं वन्दे पुनाथस्वामिदेवताभ्यो नमः सुप्रैतं सुप्रसन्नप्रदाभमन्तोर्भवन्तः चण्डीश्वरवरप्रसाद सिद्ध्यर्थेन यथाशक्ति पूर्णनिर्माल्यान् विसर्जनं कृत्वा आभरणार्चनां च करिष्ये ऐं ह्रीं श्रीं ॐ घण्टायां ब्राह्मणमावाहयामि पुष्पेशमावाहयामि बिल्वदलेश सदाशिवमावाहयामि गन्धे पृथिवीमावाहयामि तैले पितृमावाहयामि भस्मै त्रयम्बकमावाहयामि नागाभरणे शेषमावाहयामि रुद्राक्षमलयां रुद्रमावाहयामि चत्रे चन्द्रमावाहयामि चामरसवायुमावाहयामि वेद्यां वृषभमावाहयामि आदर्शनिसागरमावाहयामि पादयोः अमरमावाहयामि गणिकार्के शास्त्रसमावाहयामि परिकार्के शमगणामावाहयामि ऐं क्लीं श्रीं ॐ आधारशक्त्यै नमः कार्तिकवाहनाय नमः वग्निधन्ताय नमः कुण्डलीपृथकाय नमः मूलाप्रकृत्यै नमः मृच्चाय नमः कूर्माय नमः वराहाय नमः अष्टनागेभ्यो नमः अष्टदिग्बालकेभ्यो नमः पृथ्वीमण्डलाय नमः प्राग्दिग्द्वारद्वारस्य नमः शङ्करदये नमः पद्मनदये नमः सप्तसागरेभ्यो नमः रत्नदीपाय नमः कैलासगिरये नमः तत्रमानससरोवराय नमः गङ्गानदीमहानेभ्यो नमः सर्वकनाशनाय नमः नवरत्नप्राकाराय नमः तन्मध्ये अखण्डबिल्ववाटिकाय नमः तन्मध्ये चिन्तामणिगृहराजाय नमः गं गणपतये नमः दुं दुर्गाय नमः संसरस्वत्यै नमः श्रीमहान् काशी विश्वनाथ स्वामी देवताभ्यो नमः प्रातःकाले यथाशक्ति पूर्णबलाकृष्णस्नानं च करिष्ये प्रातःकालसमये आवरणार्चनां च करिष्ये उपरे श्रीमहान् काशी विश्वनाथ स्वामी देवताभ्यो नमः शुद्धोदकस्नानम् आपोहिष्टामयो भवः सानवोर्ध्वे ददातनां महेरणाय चक्षसे योगसिपतमोरसः तस्वादीते अनः उषितिरवमात्रः तस्मा अरङ्गमामवोय सक्षयाहि चिन्विताः आभोजनियताश्चरः पूर्णशुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरे काशी विश्वनाथ स्वामी देवताभ्यो नमः सुप्रैतो सुप्रसन्नवरदाभवन्तः काशी विश्वनाथ स्वामी देवताभ्यो नमः आप्यायस्वदमेकतें विश्वधस्वमृष्णियं भवावाजस्वसङ्गतें अप्सवे सोमो पर्वेतों अन्तर्विश्वाह्नवेषद अग्निञ्च विश्वसोममापच विश्वभेषजीं गौरीमिमाय सलिलान् दक्षते कपते द्वपते सा च दशपथीम् अष्टापदे नवपदे भूभुषीं सहस्राक्षरा परमे व्योमन्नं क्षीरेण स्थापयामि क्षीरस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि दधिक्राभण्णो शुद्धोदकस्नानम् उपरे दधिक्राभण्णो अकाशं दिष्णो महालस्वस्य भाजनः